श्रीमात्रे नमः। ओम खं ब्रह्म। अद्य वयं नाट्यवाङ्मयस्य 50 भागस्य अवशिष्टनाटकम् इत्यस्य विषये वयम् आलोचनां कुर्मः। तर्हि अयान्तु विषयारम्भं करिष्यामः। नरसिंहशूरिणा कीदृशं नाटकं रचितं हम्मीरमदमर्दनम् इत्याख्यम्। हम्मीरमदमर्दने नाटके कति अंकाः सन्ति? 5 अंकाः। ढोलकनरेशस्य वर्णना कस्मिन् नाटके कृता? हम्मीरमदमर्दने। पार्थपराक्रमव्यायोगस्य रचयिता कः? प्रह्लादः। पार्थपराक्रमव्यायोगे कः विषयाः आलोचिताः? विराटगोहरणासक्तानां कौरवाणाम् उपरि पार्थस्य विजयवर्णिताः। भीमविक्रमव्यायोगं कः प्रणीतवान्? मोक्षादित्याः। प्रवृद्धरोहिणीयम् इति नाटकं कः प्रणीतवान्? रामभद्रमुनिः। प्रवृद्धरोहिणीय नाटके कति अंकाः सन्ति? 6 अंकाः। प्रद्युम्नाभ्युदयम् इति नाटकं केन रचितं? रविवर्मणा। प्रद्युम्नाभ्युदय नाटके कति अंकाः सन्ति? 5 अंकाः। प्रद्युम्नस्य राजपुत्री का प्रभावती? हस्तिमल्लस्य नाटकानि कानि कानि भवन्ति? विक्रान्तकौरवम्, मैथिलीकल्याणम्, अञ्जनापवनञ्जयम्, सुभद्रा, उदयनराजम्, भरतराजम्, अर्जुनराजम्, मेघेश्वरम्। 7 नाटकानि सन्ति। विक्रान्तकौरवे कति अंकाः सन्ति? 6 अंकाः। विक्रान्तकौरवे नाटके कः विषयाः वर्णिताः? सोमप्रभस्य राज्ञः पुत्रस्य जयकुमारस्य अकम्पनस्य पुत्र्याः सुलोचनायाः च विवाहः वर्णितः। विक्रान्तकौरवे कौ द्वौ रसौ प्रधानौ भवताः? शृङ्गारवीरौ ययातिचरितम् इत्याख्यस्य नाटकस्य रचयिता कः? वारंगराजाः। रुद्रदेवाः। प्रतापरुद्रीयकल्याणं नाटकं केन रचितं? विद्यानाथेन। प्रतापरुद्रकल्याण नाटके कति अंकाः सन्ति? 5 अंकाः। प्रतापरुद्रीयकल्याणम् इति नाटकस्य अन्यनाम किम्? प्रतापरुद्रयशोभूषणम्। अद्य एतावत् पर्यन्तं 50 भागस्य विषये वयम् आलोचनां कृतवन्तः। श्वः 51 भागस्य विषये आलोचनां करिष्यामः। अतः सर्वेभ्यः धन्यवादाः। नमो नमः।